श्री स्तोत्र। श्री धनदा उवाच देवी देवमुपागम्या नीलकण्ठं मम प्रियं कृपया पार्वतीप्राह शङ्करं करुणाकरं श्रीदेव्युवाच ब्रूहीवल्लभसाधूनां दरिद्राणां कुटुम्बिनां दरिद्रदलनोपायमञ्जसैव धनप्रदम् शिव उवाच पूजयान् वाक्या, मिदमाह महेश्वरः उचितं जगदम्बासि तव भूतानुकम्पया ससीतम् सानुजं रामं साञ्जनेयम् सहानुगम प्रणम्य परमानन्दम् वक्षेहं स्तोत्रमुत्तमम् धनदम् शद्दधानानां सद्यः सुलभकारकं योगक्षेमकरं सत्यं सत्यमेव वचो मम पठन्तः पाठयन्तोऽपि ब्राह्मण्यैरास्तिकोत्तमै धनलाभो भवेदाशु नाशमेति दरिद्रता भूभवां शभवाम् भूत्यै भक्तिकल्पलताम् शुभाम् प्रार्थयेत्ताम् यथा कामं कामधेनुस्वरूपिणीं धनदे धनदे देवी दानशीले दयाकरे त्वं यदर्थम् यदर्थं म्यहम् धरामरप्रिये पुण्ये धन्ये धनदपूजिते सुधनम् धार्मिके देहि यजमानाय सत्वरम् रम्ये रुद्रप्रिये रूपे रामरूपे रतिप्रिये शिखी सखमनो मूर्ते प्रसीदप्रणते मयि आरक्तचरणाम्भोजे सिद्धिसर्वार्थदायिके दिव्याम्भरधरे दिव्ये दिव्यमाल्यानुशोभिते समस्तगुणसम्पन्ने सर्वलक्षणलक्षिते शरश्चन्द्रमुखे नीले नीलनीरजलोचने चञ्चरीकचमूचारु श्रीहारकुटिलालके मत्ते भगवती मातः कलकण्ठरवामृते हासावलोकनैर्दिव्यैर्भक्तचिन्तापहारिके रूपलावण्यतारुण्य कारुण्यगुणभाजने क्षणत्कङ्कणमञ्जीरे लसल्लीलाकराम्बुजे रुद्रप्रकाशिते तत्त्वे धर्माधारे धरालये प्रयच्छयजमानाय धनम् धर्मैकसाधनम् मातस्त्वम् मे विलम्बेन दिशस्व जगदम्बिके कृपया करुणागारे प्रार्थितं कुरु मे शुभे वसुधे वसुधारूपे वसुवासववन्दिते धनदे यजमानाय वरदे वरदा भव ब्रह्मण्यै ब्राह्मणै पूज्ये पार्वती शिवशङ्करे स्तोत्रम् दरिद्रताव्याधिशमनं सुधनप्रदं। श्रीकरे शङ्करे श्रीदे प्रसीदमय किङ्करे पार्वतीशप्रसादेन सुरेश रितम् श्रद्धया ये पठिष्यन्ति पाठयिष्यन्ति भक्तितः सहस्रमयुतं लक्षम् धनलाभो भवेद्ध्रुवम् धनदाय नमस्तुभ्यम् धनदाय नमस्तुभ्यम् निधिपद्माधिपाय च भवन्तु त्वत्प्रसादान्मे धनधान्यादिसम्पदः इति श्रीधनलक्ष्मीस्तोत्रम्